व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशवत्प्लावयन्माम् आविर्भूयाद्धनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समे विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। अधुना प्रथमाध्यायस्य तृतीयपादस्य सूत्राणां व्याख्यानं प्रचलति। अद्य सूत्रं वर्तते न विभक्तो उस्माः। इतः पूर्वम् अलन्त्यम् इति सूत्रस्य व्याख्यानं सञ्जातम्। पश्पशान्निके भगवता भाष्यकारेण उक्तमासीत् यत् उत्सर्गापवादाभ्यां तत्र शास्त्रं प्रणेतव्यं। पूर्वोत्सर्गशास्त्रमुच्यते, अनन्तरम् अपवादशास्त्रमुच्यते। अपवादशास्त्रविषयेपि तत्र स्थितिद्वयं भवति। एकम् अपवादशास्त्रं यत् तत्र सामान्यशास्त्रविषयस्थाः एव ये लक्ष्यविशेषाः तेषां विषये कार्यं करोति। फलतः सामान्यशास्त्रम् अर्थात् उत्सर्गशास्त्रं प्रपाद्य स्वकीयं लक्ष्यं साधयति। अपरं शास्त्रं भवति निषेधशास्त्रं, यत् स्वविषये सामान्यशास्त्रस्य प्रवृत्त्यभावं बोधयति। तथैव इदं न वियुक्तो स्मः इति शास्त्रं। विविधविभक्तिस्थाः सकार तवर्ग मकाराः नेताः इति सूत्रार्थः। अत्र विभक्तिपदेन कस्य ग्रहणम् इति जिज्ञासायां विभक्तिसंज्ञकाः ये प्रत्ययाः सन्ति तत्रत्यं तथा ग्राह्यम्। विभक्तिसंज्ञा विधायकं तत्र सूत्रं वर्तते विभक्तिश्च सूक्तिङौ विभक्तिसंज्ञौ स्तः इति एतस्य सूत्रस्य अर्थः वर्तते। अनन्तरम् एकं सूत्रं वर्तते प्राग्दिशो विभक्तिः। एतत् सूत्रं दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो देशकालेष्वस्तातिः इति सूत्रात् प्राक् ये प्रत्ययाः विहिताः सन्ति तेषां विभक्तिसंज्ञा विधायकं सूत्रं वर्तते प्राग्दिशो विभक्तिः। एतत् सूत्रमपि तत्र ये प्रत्ययाः विहिताः भवन्ति तेषां विभक्तिसंज्ञां विदधाति एतत् सूत्रम्। एतस्मिन् विषये तत्र वार्तिककारः पृच्छति। अत्र विभक्तिपदेन केवलं सुप्तिङामेव ग्रहणम् अथवा तद्धित् प्रत्ययानामपि ग्रहणम्। चेत् तद्धित् प्रत्ययानामपि ग्रहणं क्रियते तर्हि महती हानिः स्यात् इति कृत्वा अत्र तद्धित् प्रत्ययानां विभक्तिपदेन ग्रहणं न भवेत् इति एतस्य मुख्यम् अत्र हार्दं वर्तते। अतएव उच्यते विभक्तौ तवर्गप्रतिषेधो तद्धिते इति सूत्रम्। तत् सूत्रं कथयति तत्र विभक्तिविषये तवर्गप्रतिषेधः यद्भवति तत्र केवलं तद्धित् भिन्नेव भवतु, तद्धिते न भवतु।
अतद्धिते इति वक्तव्यम्। अर्थात तद्धित विषये तवर्ग प्रतिषेधः न भवति, तवर्गस्य तत्र इति संज्ञा भवति। तत्र कारणं किमस्ति चेत् तद्धित विषये ये विभक्तिसंज्ञकाः प्रत्ययाः सन्ति तेषां तकारस्य चेत् न भवेत् तर्हि का हानिः इति प्रश्नः भवति। तस्य विषये उच्यते इहमाभूत् कुत्र न भवेत् किमोत् इति सूत्रं वर्तते। किमः अत्प्रत्ययः भवति। तत्र प्रयोगः दत्तः वर्तते, प्रयोगद्वयं दत्तं वर्तते। क्व प्रेसन्तिव्यसे क्वर्थमासा इति। अत्र क्व इति रूपं कथं निष्पद्यते तस्मिन् विषये विचारः। तत्र कार्यमित्थमस्ति, अत्र किमोत् इति सूत्रम्। तत्र किमः तत्र सप्तम्यर्थे अत् प्रत्ययः भवति। कस्मिन् इति क्व। अत् प्रत्यय सदे किम अत् इत्यवस्था एकं सूत्रं वर्तते क्वाति इति। अत् प्रत्यय पर रहते किमः को इति आदेशः भवति। तो को इति आदेशे कृते सति अत्र वर्णसम्मेलने को इति जायते। एतस्य तस्यासर्वविभक्ति सूत्रेण अत्र अव्ययसंज्ञा भवति। तस्मात् विहिता ये प्रत्ययाः तेषां व्यादासुपः इति सूत्रेण लोपः भवति। तत्र स्वरूपं वर्तते चेत् अत्र सर्वेषु विभक्तिसंज्ञकेषु प्रत्ययेषु तवर्गस्य इति संज्ञायाः निषेधः प्रवर्तेत तर्हि किमोद्घटकस्य तकारस्यापि संज्ञा न स्यात्। क्व इति रूपसिद्धिर्न भवितुमर्हेत्। तस्मात् हेतोः अत्र तवर्गस्य प्रतिषेधः निषेधविषये तत्र अतद्धिते इति कथनीयः। नैविभक्तौ तस्माः इत्यत्र तत्र अतद्धिते इति तवर्गविषये वक्तव्यम्। तत्र भाष्यकारः पृच्छति तर्हि विभक्तौ तवर्गप्रतिषेधो तद्धिते एतद्वाक्यं स्वीकरणीयं वा आविश्यत् न स्वीकरणीयम्। भाष्यकारः इति पृच्छति। स तर्हि वक्तव्यः उच्यते न वक्तव्यः। एतद्वाक्यविशेषः न वक्तव्यः। कथम् आचार्यप्रवृत्तिर्ज्ञापयति न विभक्तौ तद्धिते प्रतिषेधो भवतीति। अर्थात तद्धिते विभक्तौ विभक्ति संज्ञकः यः तद्धित प्रत्ययः तस्मिन् विषये एतस्य विभक्तौ कुस्मः इति सूत्रस्य प्रवृत्तिरेव न भवति। कथं न भवति, किं कारणं यन्न भवति, तत् एकं ज्ञापकं वर्तते। सूत्रमस्ति इदमस्थमुः। अनेन तत्र इत्थम् इति प्रयोगस्य सिद्धिर् भवति। स्थम् प्रत्ययः भवति। इदमस्थमुः इति सूत्रमस्ति। अत्र इदमस्थमुः इत्यत्र उकारः कथं कृतः वर्तते। अत्र इदम शब्दस्य तत्र प्रकारवचने स्थम् प्रत्ययः भवति। अत्र उकारः किमर्थः कृतः ततोच्यते उकारः एवमेव उकारग्रहणस्य प्रयोजनं येन मकारस्य संज्ञा न स्यात्। तदा उच्यते न विभक्तौ तस्मात् इति सूत्रेण मकारस्य संज्ञा प्रतिषेधः स्यात्। फलतः अत्र उकारग्रहणं व्यर्थमेव। तद्व्यर्थं सत् कल्पयति यत् तद्धितविषये न विभक्तौ तस्मात् इति प्रतिषेधस्य प्रवृत्तिर्न भवति। एवं रूपेण ज्ञापनं भवति। अनेनैव ज्ञापनात् किमोत घटकस्य
युमोत् इत्यत्र अत प्रत्यय घटकस्य तकारस्यापि इति संज्ञायाः निषेधस्य प्राप्ति अत्र न वियुक्तो तस्मात् सूत्रेण भवितुमर्हेत् अनेन ज्ञापनात्। फलतः अत्र न कश्चन दोषः न च एतस्य वाक्यस्य आवश्यकता वर्तते इति समाहितं बहुधा भाष्यकारेण। यदयं यस्वहि इति मकारस्य इति संज्ञा परित्राणार्थम् उकारम् अनुबन्धं करोति तेन ज्ञाप्यते यत् नियुक्तौ तस्मात् सूत्रस्य तद्धितः या विभक्ति संज्ञकः प्रत्ययः तस्मिन् विषये नियुक्तौ तस्मात् सूत्रस्य प्रवृत्तिर्न भवति इति एवं रूपेण तत्र ज्ञाप्यते। एतस्मिन् विषये तत्र कश्चन विचारः आचार्य कैयटस्य आचार्य नागेशस्य वर्तते। तस्मिन् विषये किञ्चित् ध्यानं देयं भवति। कैयटः प्रतिपादयति इति संज्ञायाः परित्राणार्थम् इति साधनं कृतेति पंचमी तत्पुरुषः शेषविवक्षायां वा षष्ठी समासः। इति संज्ञायाः परित्राणार्थम् इति साधन कृता इति पंचमी तत्पुरुषः। अत्र पंचमी तत्पुरुषः वर्तते। इति संज्ञायाः परित्राणार्थम् इति संज्ञा परित्राणार्थम् चेत् इति संज्ञायाः परित्राणार्थं षष्ठी विभक्ति अपि कर्तुं शक्यते। शेषविवक्षायां षष्ठी समासः। अनेन उकारेण अनुमीते येषां प्राग्देशो विभक्ति संज्ञा तेषां न वियुक्तो इति संज्ञा न निषिध्यते। एवं रूपेण तत्र ज्ञापनं भवति यथा अस्माभिः पूर्वोक्तम्। एवम् अत्र समाधानं तथैव कृतमत्र वर्तते। अत्र इति संज्ञायाः परित्राणार्थम् इति विषये नागेशभट्टः प्रस्तौति इटोत् इत्यादीनां मुखार्थसखार्थत्व प्रतिज्ञया श्रवणाभावस्य बोधितत्वात् तत्प्रतिज्ञयैव तेषु न विभक्तो इत्यस्य अप्रवृत्तिः न तद्धिति इत्यसङ्गतम्। इटोत् इति सूत्रं वर्तते। इटोत् इत्यत्रापि तकारः वर्तते। इटोत् इति सूत्र विषये तत्र चिन्त्यते अत्र इटोत् इति सूत्रस्य अर्थः भवति लिगादेशस्य इटः अत् एधे इति रूपं निष्पद्यते। इटोत् इत्यादीनामपि अत्र कथं स्यात्? यतोहि अत्र उत्तमपुरुषस्य एकवचनस्य इटः स्थाने अत् इति आदेशः भवति। स्थानिवद्भावेन तत्र तिङ् प्रत्ययत्वस्य तत्र अतिदेशः क्रियते। तेन तस्य विभक्ति संज्ञा वर्तते। तर्हि तस्य तकारस्य इति संज्ञा नैव स्यात्। यदा इति संज्ञा न स्यात् तर्हि तत्र प्रयोगेऽपि तकारः श्रूयेत इति प्रश्नः। तत्र कथं समाधानं करणीयं भवेत् इति प्रश्नः उत्थापितः नागेशभट्टेन। यद्यपि पूर्णः प्रश्नः अत्र न उत्थापितः, किन्तु यत् समाधानं तेन दत्तं तेन प्रश्नस्य स्थितिर्भवत्येव। प्रश्नं विना समाधानस्य असम्भवत्वात्। अतः इटोत् इति सूत्रे यः तकारः तस्य इति संज्ञा कथं स्यात् चेदुच्यते अत्र इटोत् इति यः तकारः सः आदेशभूतः वर्तते इति कृत्वा तस्य संज्ञा भवितुमर्हति। विभक्ति संज्ञा तस्य नास्ति। किन्तु तत्र प्रत्ययत्वाभावात्
एधेय एवं भूतानां प्रयोगाणां तत्र निर्विभक्तिकत्वं स्यात्। अतः तत्र विभक्तित्वधर्मः प्रत्ययत्वधर्मः आनीय एव। यदा सः धर्मः आनीयते तर्हि स विभक्तिसंज्ञकः भवति। अतः तत्र प्रवृत्तिः न भवति। अत्र नागेशभट्टः समाददाति इटोत् इत्यादीना मुक्सुखार्थत्व प्रतिज्ञया श्रवणाभावस्य बोधितत्वात् तत्प्रतिज्ञयैव तेषु न अर्थात् तत्र मुखसुखार्थः तकारः वर्तते। यथा इटो इत्यत्र मुखसुखार्थः तथैव किमोत् इत्यत्रापि मुखसुखार्थः, अतः तत्र कश्चन न दोषः इत्यपि समाधानं वक्तुं शक्यते। न विभक्तौ इत्यस्य अप्रवृत्तिः न तद्धित इत्यस्य कथनस्य आवश्यकता नास्ति। एवं रूपेण एतत् वार्तिकमेव अनेन नागेशभट्टकथनेन प्रत्याख्यातं भवति। एतस्मिन् विषये तत्र टिप्पणीकारः यः वर्तते शिवदत्तदाधिमथः सः समादधाति न विभक्तो इत्यादि निर्देश सिद्ध्या न घटितम् अनित्यम् इति परिभाषयैव इष्टसिद्धिरिति परे। अर्थात् न घटितम् अनित्यम् यदा इत्थम् उच्यते तदा न विभक्तो तस्मात् इति निषेधः अनित्यः भवति। क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। इष्टस्थलेषु प्रवर्तते यत्र तस्य प्रवृत्तौ प्रयोगसिद्धौ हानिः भवति तत्र एतत्सूत्र न प्रवर्तते। अतः किमोत् इत्यत्र इटोत् इत्यत्र एतत्सूत्रस्य प्रवृत्तिरेण भवति। प्रवृत्त्यभावात् निषेधाभावः इति वक्तुं शक्यते। मुखसुखार्थपदस्यापि उच्चारणपदपर्यायतया परिभाषयैव इष्टसिद्धिः मुखसुखार्थपदस्यापि उच्चारणपदपर्यायतया उच्चारणानाम् अपि इत्थम् अस्त्येव इति यत् कथनं भाष्यकारस्य या नागेशभट्टस्य वर्तते तस्य संज्ञा भवति। अत्र एतस्य जनस्य कथनं वर्तते यत् यथा नागेशभट्टेनापि भगवता भाष्यकारेणापि स्वीकृतं यत् प्रवृत्तौ सत्यामेव तत्र अनुबन्धस्य इति संज्ञा भवति। यस्मिन् समये इटोत् इत्यनेन अत् इति आदेशः भवति। एवमेव किमोत् इत्यनेन यतोहि अत्र सप्तम्यर्थे भवति। कस्मिन् इति सप्तम्यर्थे यदा तत्र अत् भवति इति इटोत् इत्यत्र तु न दोषः। इटोत् इत्यत्र तु अत् इति विधाने सति तस्य संज्ञायां जातायाम् अनन्तरं स्थानिवदादेशोऽल्विधौ इति सूत्रेण अत्र प्रत्ययत्वधर्मः विभक्तित्वधर्मः आयाति। फलतः न काचन हानि इति वक्तुं शक्यते। किमोत् इत्यत्र तथा नास्ति। यतोहि तत्र सप्तम्यर्थेव तस्य अत् प्रत्ययस्य विधानं भवति। विभक्तिसंज्ञापि तत्र विधानकाले एव जायते। अतएव लिखितं वर्तते अत्र दिक्शब्देभ्यः इत्यतः वक्ष्यमाणाः प्रत्ययाः विभक्तिसंज्ञास्तु। एते तत्र ये प्रत्ययाः वर्तन्ते ते सर्वेपि तेषां तत्र शीघ्रमेव तेषां तत्र इत्संज्ञा तत्र विभक्तिसंज्ञा भवति। अनन्तरम् इत्संज्ञायाः भवति। इत्संज्ञायाः पूर्वमेव तत्र विभक्तिसंज्ञा प्रवर्तते। अतः अति इत्यकारस्य इत्संज्ञाविषये प्रश्नः भवितुमर्हत्येव। फलतः अत्र विभक्तौ
तवर्ग प्रतिषेधो अतद्धिते यत् कात्यायनस्य कथनं वर्तते तत् उचितमेव अस्ति। यद्देतद् ज्ञाप्यते इदानीम् इत्यत्र प्राप्नोति। इत्थं ज्ञाप्यते यत् मकारः यः वर्तते अत्र उकारः यः वर्तते स तथा ज्ञापकः भवति, किन्तु इदानीम् इति अत्र दानीं च इति सूत्रं वर्तते। तो दानीं च इति सूत्रम् इदं शब्दात् सप्तम्यर्थे दानीम् इति प्रत्ययं विदधाति। तत्र चेत् एतद् वाक्यं न क्रियते विभक्तौ तवर्ग प्रतिषेधो तद्धिते तर्हि दानीम् इति मकारस्यापि संज्ञा प्राप्नोति। तदर्थं किं करणीयम्? एतस्य समाधानं भाष्यकारः प्रस्तौति। इत कार्याभावात् इत संज्ञा न भविष्यति। तात्पर्यं किमस्ति? यत्र कार्यं करणीयं भवति तत्रैव तत्संज्ञा प्रवर्तते। यत्र तादृश्याः संज्ञायाः किमपि प्रयोजनं न भवति तत्र संज्ञा कार्यं न प्रवर्तते। प्रयोजनम् अनुद्देश्य मन्दोऽपि न प्रवर्तते इति नियमस्य जागरूकत्वात् तत्र समाधानं विदधाति। एतस्य प्रश्नस्य भाष्यकारः इदमस्ति इत कार्यम्। किम् इत कार्यमस्ति चेत् दानीं घटकस्य मकारस्य इति संज्ञा स्यात् तर्हि मिदिचोन्त्यात् परः इति सूत्रेण इदं शब्दात् अन्त्यात् अचः परः दानीम् इति प्रत्ययः स्यात्। एवं रीत्या यदा इत संज्ञायाः प्रयोजनं वर्तते तर्हि भवान् कथं कथयति इत प्रयोजनाभावात् इत संज्ञा न स्यात्? एतस् अत्र प्रयोजनम् एतस्य भवितुमर्हति। तदा उच्यते यतोहि एकं सूत्रं वर्तते इदम इष्। इदमः इष् भवति विभक्तौ परे इति सूत्रात्। अत्र विभक्तौ परे अर्थात विभक्ति प्रत्यय विवक्षित विषये एवं रूपेण तत्र चेत् व्याख्यायते। तदा अस्मिन् इति विवक्षायामेव इदमः इष आदेशः भवति, अनन्तरं दानीमिति प्रत्ययः भवति, तर्हि न काचन हानिः। इषम् इत्यत्र केवलम् इ अवशिष्यते। तर्हि मकारस्य संज्ञापि भवति चेत् तदा न काचन हानिः। यतोहि अन्त्यः अच् इकारः भवति, अनन्तरं दानीमिति फलतः इदानीमिति रूपं सिद्ध्यति, न कश्चन दोषः। प्रतिपादितः तथा भाष्यकारः इष भावे कृते नास्ति विशेषः मित्योन्त्यात् परः इति वा परत्वे प्रत्ययः परः इति वा। प्रत्ययः परः भवति, प्रत्ययः परश्च इत्यस्मात् चेत् तथा गृह्यते, तदापि इ इत्यस्मात् परः दानीम् इत्यत्र इदानीं सिद्ध्यति। चेत् अन्त्यात् अचः परः मित् भवति, मिथ्योन्त्यात् परः इति सूत्रेण, तदानीमपि इ इत्यस्मात् परः दानीम् इति स्यात्, इदानीं रूपं सिद्धं स्यात्, न कश्चन दोषः। तत्र उच्यते स एव तावत् इष भावः न प्राप्नोति। किं कारणं? प्राग्दिशः प्रत्ययेषु इत्युच्यते। तात्पर्यम् इत्थं वर्तते, यावत् दानीम् इति प्रत्ययः न भवति तावत् इदम इष इति सूत्रात् इष भावः न भवितुमर्हति। कथं? प्राग् दिश् प्रत्ययेषु परेषु, प्राग्दिश् प्रत्ययेषु विभक्ति संज्ञकेषु परेषु इदमः इष् भवति इति सूत्रार्थः। तो यावत् दानीमिति प्रत्ययः न भवति इदं शब्दात् तावत् इष् भावोऽपि न भवितुमर्हति। परतः चेत्
पूर्वं दानीं भवति स्वभावात् पूर्वमेव दानीं क्रियते तर्हि अन्त्यात् अचः परः दानीम् इति स्यात् तर्हि इदानीं श इति स्वरूपं स्यात्। अस्याम् अवस्थायाम् अत्र यदा इदम् इष् इति इष् क्रियते तर्हि तन्मध्यपयता तद्ग्रहणेन गृह्यते इति नियमात् सम्पूर्णस्य इदानीं श इति समुदायस्य ग्रहणं स्यात्। तस्मिन् स्थाने इष् इति भावः स्यात्। फलतः इदानीति रूपस्य सिद्धिः असम्भवा भवेत् इति प्रश्नस्य आशयः। तथैव प्रतिपाद्यते स एव तावत् ईशभावः न प्राप्नोति। किं कारणं? प्राग्दिशः प्रत्ययेषु इत्युच्यते। अर्थात् प्रत्ययोत्पत्तेः पूर्वम् इदम् इष् इत्यस्य प्राप्तिर्नास्ति। कः पुनः अर्हति ईशभावं प्राग्दिशः प्रत्ययेषु वक्तव्यम्? अत्र कः पुनः अर्हति ईशभावं प्राग्दिशः प्रत्ययेषु वक्तुं चेत् प्राग्दिशः प्रत्ययेषु परेषु ईशभावो भवति चेदित्थम् उच्यते। तर्हि प्राग्दिशेऽर्थेषु ईशभावः स्यात् तर्हि दोषः कः भवति? तावत् उच्यते प्राग्दिशः प्रत्ययेषु परेषु ईशभावः भवति। अत्र प्रमाणं किं वर्तते? तो अत्र सूत्रमेव अस्ति। किं सर्वनाम बहुभ्यो दिव्यादिभ्यः इति अधिकारसूत्रं वर्तते। किं शब्दात्? सर्वनाम संज्ञकात् शब्दात् बहुशब्दात् तत्र अद्व्यादिभ्यः यत्र सर्वनामसु द्व्यादिः तत्र द्वियुष्मद् अस्मत् भवत् इति शब्दान् विहाय एव तत्र प्राग्दिशः प्रत्ययाः भवन्ति। यदा किं सर्वनाम बहुभ्यः दिव्यादिभ्यः प्रत्योत्पत्तिः तर्हि प्राग्दिशोऽर्थेषु ईशभावः इति तत्र उक्तं वर्तते। एतस्मिन् विषये कैयटः प्रतिपादयति यद्येवं यथेष्टम् अवधिमत् कल्पना इत्यत्र अर्थः अवधिमत्वेन आश्रियते। यथेष्टम् अवधिमत् कल्पना इत्यत्र अर्थावधित्वम् आश्रियते। अर्थात् अवधि अत्र अर्थस्य भवति। तात्पर्यं किम्? प्राग्दिश प्रत्ययाः ये सन्ति विभक्तिसंज्ञकाः तेषां यः अर्थः तस्मिन् अर्थे विवक्षिते सति किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः प्रकृतिभ्यः तत्र एते विभक्तिसंज्ञकाः दानीं तत्र एते प्रत्ययाः भवन्ति। अतः न कश्चन दोषः। तो तत्र अनुत्पन्ने एव प्रत्यये ईशभावः यदा इत्थं स्वीक्रियते तत्र तेषु अर्थेषु विवक्षितेषु तत्र प्रत्ययः भवन्ति तदा अर्थस्य विवक्षायाः सत्त्वात् पूर्वम् ईशभावः प्रत्ययात् पूर्वमेव स्यात्। ततः प्रत्ययः चेत् पूर्वं प्रत्ययः क्रियते तदा मित्वात् अचोन्त्यात् परे दानीम् इति कृते तन्मध्यपयता तद्ग्रहणेन गृह्यते इति नियमात् सर्वस्यापि ग्रहणं भवितुमर्हेत्। फलतः दानीं च इति सूत्रमेव व्यर्थं स्यात्। कथम्? इदानीति प्रयोगस्य असम्भवात्। अतः अत्र इयमेव कल्पना कार्या यतो हि अत्र दानीं च इति सूत्रस्य अर्थः ह्यः क्रियते या अन्ये तत्र ये प्रत्ययाः सन्ति तेषामपि तथैव। किं सर्वनाम बहुभ्यः दिव्यादिभ्यः
प्राग्दिशः प्रत्ययः क्रियन्ते विभक्त्यर्थे एव भवन्ति इति सर्वे प्रत्ययाः। तो तस्य अर्थस्य विवक्षिते सति इदम् इष इति सूत्रस्य एवमेव अन्यत् सूत्रं वर्तते एतोतौ रथोः। एवं रूपेण एतेषाम् आदेशविधायकानां सूत्राणां प्रवृत्ति प्रत्योत्पत्तेः पूर्वं भवति, अतः न कश्चन दोषः इति समाधानम् अत्र कृतं वर्तते। एतस्यैव समाधानस्य तत्र समर्थनं नागेशभट्टेनापि कृतं वर्तते। अत्र अग्रे विचारः भवति एवं तर्हि तदोप्ययं वक्तव्यः ततश्च मिदतोन्त्यात् परत्वेन न सिद्ध्यति। अर्थात् यदा यदा तदा इति भवति तदोदाच इत्यनेन द इति आदेशः भवति। तर्हि एवं तर्हि तदोपि अयं वक्तव्यः अर्थात् तदोदाच इति चकारेण अनुप्रश्नात् तत्रापि तत्र इदानीम् इति यस्य भवति तेन इदानीं तदानीम् एव रूपेण जायते। तो अत्र कथं स्यात्, यतोहि तत्रापि तथा करणीयम्। अन्यथा तत् शब्दादेव पूर्वं तत्र दानीं स्यात् तर्हि तन्मध्यपरितेन सर्वस्य ग्रहणात् तस्मिन् स्थाने तो इति आदेशः स्यात् तर्हि तदानीं शब्दस्य सिद्धिः न भवति। अतः तदोदाच इत्यत्रापि तथा विधानं करणीयम्। अतएव कथे एवं तर्हि तदोपि वक्तव्यः तदश्च विदिचोन्त्यात् परत्वेन न सिद्ध्यति तदोदाच इति चकारेण अनुकर्षणात् दानी इति प्रत्ययस्य विधानं भवति। ननु च अत्रापि अत्वे कृते नास्ति विशेषः विदिचोन्त्यात् परः इति वा परत्वे प्रत्ययः परः तदा उच्यते तत्र दोषः नास्ति। यतोहि यदा तत् इति शब्दः आयाति प्रत्ययस्य विवक्षा भवति तस्मिन् समये अर्थे विवक्षिते सति तत्र यदादिनामः इति सूत्रेण तत्र अत्वे पररूपे कृते त इति रूपेमेव सिद्ध्यति। तदा दानीम् इति प्रत्ययः कहते दा इति प्रत्ययो वा क्रियते तदा तदा इति तदानीम् इति रूपस्य सिद्धिः स भवति तत्र न कश्चन दोषः। ननु च अत्रापि अत्वे कृते नास्ति विशेषः विद्योन्त्यात् परः इति वा परत्वे प्रत्ययः परः इति वा। अर्थात् यदा तत्र यदादीनां सूत्रेण अत्वं क्रियते पररूपं क्रियते तर्हि त इति रूपं सिद्ध्यति तर्हि मुच्योन्त्यात् परः इति सूत्रस्य प्रवृत्तिर् स्याद् वा अथवा प्रत्ययः परश्च इत्यस्य उपस्थितिः स्याद् वा न कश्चन दोषः। तथा समाधानः। तत्र प्रश्नः भवति भवान् कथयति यत् तदादीनां इति सूत्रेण अत्र अत्वं प्राप्नुयात् अत्वे सति न कश्चन दोषः इत्योन्त्यात् परः इति स्यात् वा प्रत्ययः परः इति वा। तत्र अत्वमेव दोषः। कथं त्यदादीनाम् इति सूत्रं विभक्तौ परे अत्वं विदधाति तद्धि अत्वं न प्राप्नोति। किं कारणं विभक्तौ इत्युच्यते अर्थात् विभक्तौ परे त्यदादिगणपठितानाम् अकारान्तादेशं विदधाति एतत् सूत्रम्। तर्हि अत्र विभक्तिसंज्ञां किं दा इति प्रत्ययः दानीम् इति प्रत्ययः तो तस्मिन् प्रत्यये परे एव अत्वस्य स्थितिः स्यात्। पूर्वं प्रत्ययः अनन्तरम् अत्वं चेत् पूर्वं प्रत्ययः स्यात् तर्हि इदानीं तत्र दोषः स्यात्। दकारात् पूर्वमेव तघटकस्य अकारात् परः दानीम् इति प्रत्ययस्य स्थितिः स्यात्। फलतः त दानीं द इत्यवस्थायां यदा तो इति आदेशः क्रियते तर्हि तत्र तदानीम् इति रूपस्य सिद्धिः न भवितुमर्हति इति दोषः आपत्तिः। तद् यत्तो न प्राप्नोति किं कारणं विभक्तो इत्युच्यते। अत्र कश्चन नूतनं समाधानम् अत्र भगवता भाष्यकारेण कृतम्।
एवं तर्हि यकारान्तः दानीं करिष्यते। अत्र यकारान्तः दानीम् इति प्रत्ययः अत्र स्वीकृतः भवति। अर्थात् दानीं य इति रूपं तस्य भवति। दानीं च इति सूत्रम्। तो चकारेण लोपो व्योर्वलयोः, लोपो व्योर्वलि इत्यत्र यः अकारः यकारः तस्य अत्र अनुकर्षणं विधाय अत्र तस्य प्रश्लेषः क्रियते। तदानीं य च इति रूपेण अत्र यकारः अर्थात् तत्र दानीं य इति स्वरूपं भवति एतस्य प्रत्ययस्य। यदा दानीं य इति स्वरूपं भवति तर्हि तत्र यकारः यकारस्य इति संज्ञा स्यात्, मकारस्य संज्ञा नैव स्यात्। यदा यकारस्य इति संज्ञा स्यात् तर्हि दानीम् इत्यत्र उपदेशत्वाभावात् अत्र मकारस्य इति संज्ञायाः प्राप्तिरेव स्यात्। फलतः न कश्चन दोषः। तदा उच्यते चेत् दानीं च इति सूत्रे यकारः भवति, तो दानीं य च इति स्वरूपं सूत्रस्य स्यात्, किन्तु तथा तु न दृश्यते। दानीं च अत्र मकारः एव श्रूयते। तदा मकारस्य तत्र अनुस्वारे परसवर्णे गच्छति, तत्र यकारः एव श्रूयते दानीं च इति रूपेण, किन्तु तत्र मकारः श्रूयते। उच्यते लुप्त निर्देशः यकारः। अत्र लुप्त निर्देशः वर्तते, स न श्रूयते, अर्थात् तस्य लोपः तत्र वर्तते। एतस्मिन् विषये अत्र कैयटः किञ्चित् चिन्तयति। भवतु नाम अत्र दानीं च इति यत्र वर्तते यकारः, यकारस्य प्रश्लेषः क्रियते, किन्तु यकारस्य लोपः कथं स्यात्? भवता उच्यते यकारस्य प्रश्लेषः, तो यकारस्य लोपः केन सूत्रेण स्यात्? हलन्त्यमित्येन। यः संयोगान्तस्य लोपः इति सूत्रेण लोपः स्यात्। यकार यकारोन्त्यत्वम् अनुभवन् मकारस्य अन्त्यत्वं प्रतिबध्नाति। यकारस्य संयोगान्तस्य इति लोपः क्रियते। यद्येवं मकार एव उपदेशे अन्त्यः श्रूयते इति प्राप्नोत्येव मकारस्य संज्ञा नहि तदस्ति पूर्वत्र सिद्धमिति मकारस्य इति संज्ञायां यलोपस्य सिद्धत्वात् अन्त्यत्वाभावात्। एवं रूपेण अत्र कश्चन विचारः नागेश्वर तत्र कैयटेन विहितः वर्तते। कः एतस्य आशयः? यकारोन्त्यत्वम् अनुभवन् मकारस्य अत्यन्तं प्रतिबध्नाति। मकारः तत्र अन्त्यः न भवति, फलतः तस्य लोपः न क्रियते। यकारस्य लोपः केन सूत्रेण स्यात्? अत्र संयोगान्तस्य लोपः इति सूत्रेण स्यात्। तर्हि कथम् अत्र क्रियते? यद्येवं मकारः एव उपदेशः अन्त्यः श्रूयते तदा तत्र मकारस्य संज्ञा प्राप्नोति, किन्तु अत्र विचारयति अत्र संयोगान्तस्य लोपः यत् सूत्रं वर्तते तत्सूत्रं तत्र अष्टमाध्याये पठितः वर्तते। संयोगान्तस्य लोपः इति सूत्रम् तत्र तस्य अष्टमाध्याये पठितत्वात् तत्र अष्टमाध्यायस्य द्वितीयपादस्य त्रयोविंशं सूत्रं वर्तते। एतच्च ये सूत्रं वर्तते मिदचोन्त्यात् परम्। पूर्वत्र सिद्धम् इति दृष्ट्या एतस्य यकारलोपस्य असिद्धत्वात् मकारस्य लोपः न भवति। पूर्वत्र सिद्धमिति मकारस्य इति संज्ञायां यलोपस्य सिद्धता अत्यन्ताभावात् तस्य इति संज्ञा न भवति, फलतः न तत्र कश्चन दोषः इति समाधानम् अत्र दत्तवान्। एतस्मिन् विषये नागेशभट्टः किञ्चित् भिन्नं चिन्तयति। सः कथयति संयोगान्त लोपः इति लोपस्य कथनं यद् वर्तते कैयटस्य तत् उचितं नास्ति, चिन्त्यमिदम्।
कथम यकारस्य लोपः न कथमपि भवितुमर्हति। कथम यतोहि अत्र संयोगान्तस्य लोपः चेत् इति सूत्रेण अत्र यः लोपः स्यात् तर्हि यणः प्रसिद्धो वाच्य इति सूत्रेण तस्य निषेधः स्यात्। फलतः अत्र किं करणीयं तर्हि तस्य समाधानम् एतदेव उचितं वर्तते। तस्माच्च शब्दनिमित्तकः लोपविर् इति लोपः इति वक्तुमुच्यते। अत्र लोपो व्योर्वलि तस्माच्च शब्दनिमित्तकः लोपविर् इति लोपः इति वक्तुमुच्यते। लोपो व्योर्वलि इति सूत्रेण तस्य लोपः भवति। एवं तत्र समाधानं दत्तं वर्तते। अत्र पूर्वत्र सिद्धमिति मकार संज्ञायां यलोपस्य सिद्धत्वात् अन्त्यत्वाभावात् इति यत् उचितं नागेश कैयटेन तस्य विषये चिन्तयति। वस्तुतस्तु लोपो व्योरति इत्यस्य बहिरंगतया असिद्धत्वम् इत्संज्ञां प्रतिबोधति। अतः लोपो व्योर्वलि सूत्रेण यः लोपः अत्र संजातः सः बहिरंगः। फलतः अत्र तस्य बहिरंगत्वात् असिद्धत्वं भवति। फलन्त्यमिति दृष्ट्या फलतः अत्र दोषः नास्ति रूपेण तत्र भिन्नतया प्रतिपाद्यते। तत्र मुख्यं तात्पर्यम् इत्थमेव आयाति यत् दानीम् इति यत् दानीं च इति सूत्रे दानीम् इति यः प्रत्ययः सः मकारान्तः नास्ति। तत्र यकारस्य तत्र प्रश्लेषः वर्तते। यकार प्रश्लेषे नैव तत्र कार्यं स्यात्। फलतः अत्र न कश्चन दोषः। अत्र विभक्तौ तवर्ग प्रतिषेधो तद्धिते इति रूपेण अतद्धित विषये विभक्ति तत्र निमित्तो तस्मा इत्यस्य अप्रवृत्ति भवति। अत्र भूयस्यः कल्पनाः तत्र कृताः। तत्र मम दृष्ट्या यत्ताधिमत् कृत समाधानं वर्तते यत् न घटितम् अनित्यम् इति परिभाषयैव निभक्तौ तस्मा इत्यस्य अनित्यं स्वीक्रियते। फलतः तत्र इष्टस्थले यत्र न विभक्तौ तस्मा प्रवृत्तौ इष्टसिद्धिर्न भवति तत्र एतत् सूत्रं न प्रवर्तते इत्येव कल्पना क्रियते चेत् तर्हि न कश्चन दोषः इति वक्तुं शक्यते। भाष्यस्यापि तत्रैव तात्पर्यं यतो न घटितम् अनित्यम् इति वाक्यं भाष्यकार्यमेव वर्तते। भाष्यकारेण अपि तथा कथितं। फलतः अत्र न कश्चन दोषः चेत् एतस्य सूत्रस्य नित्यता स्वीकारे एव तत्र इष्टं सिद्ध्यति। तदा भाष्यकृत समाधानम् उचितं वक्तुं शक्यते। इत्थम् एतस्य सूत्रस्य विचारः भवति। अन्यसूत्रं वर्तते चुटु इति। चुटु इति सूत्रं वर्तते। एतस्य भाष्यस्य विषयेपि चिन्तनीयम्। अत्र न विभक्तौ तस्माः इत्यस्य अनन्तरं तत्र यानि अन्यानि सूत्राणि सन्ति कानि च तानि वर्तन्ते। अत्र आदिनिटुडवः इति शः प्रत्ययस्य अनयोः सूत्रयोः भाष्यं नास्ति। अनन्तरं सप्तमं सूत्रं वर्तते चुटु इति। अत्र आदिनिटुडवः इति सूत्रेण आदिपदस्य अनुवृत्तिर्भवति। शः प्रत्ययस्य इत्यनेन प्रत्ययस्य अनुवृत्तिर्भवति। तेन तत्र प्रत्ययस्य आदौ
ये चवर्गाः टवर्गाः सन्ति तेषाम् इति संज्ञा भवति इति तत्र सूत्रस्य अर्थः भवति। प्रत्ययाद्यौ चवर्गौ चवर्गटवर्गौ इति वस्तुतः इति सूत्रार्थः तत्र निष्पद्यते। अत्रापि विचारः भवति तद्धित विषये एव। तत्र इत्थं नोक्तं यत् एतत् सूत्रस्य तद्धित विषये प्रवृत्तिर्न भवति, सर्वत्र प्रवृत्तिः भवति। यथा लशक्व तद्धिते सूत्रम् उक्तम्, अत्र अतद्धिते इत्युक्तं वर्तते। तेन तद्धित विषये लशक्व तद्धिते सूत्रस्य प्रवृत्तिर्न भवति, किन्तु चुटु इति विषये तथा नास्ति। फलतः अत्र तद्धित विषयेपि एतस्य सूत्रस्य प्रवृत्तिः स्यात्, तत्र दोषः स्यात्। कः दोषः भवितुमर्हति? अत्र वार्तिककारः कथयति चुञ्चुक् चणपोश्चकार प्रतिषेधः, तेन वित्तश्चुञ्चुक् चणपौ इति सूत्रम्। अनेन सूत्रेण चुञ्चुक् प्रत्ययस्य चणप् इति प्रत्ययस्य तत्र प्रयोगः भवति। तत्र चकारस्य इति संज्ञा चुटु इति सूत्रेण स्यात्, तस्य प्रतिषेधः वक्तव्यः। चुञ्चुक् चणपोः चकारस्य प्रतिषेधो वक्तः केश चुञ्चुः केश चणः। अत्र समाधानं विदधाति वार्तिककारः एव। इदर्थाभावात् सिद्धम्, अर्थात् यत्र इत संज्ञायाः प्रयोजनं भवति तत्रैव सूत्रम् इत संज्ञा विधायकं सूत्रं प्रवर्तते। यत्र तथा स्थितिर्नास्ति तत्र तत् सूत्रं न प्रवर्तते इत्यर्थः। इत कार्याभावात् इत संज्ञा अत्र न भविष्यति इति समाधानं। भाष्यकारः कथयति अस्ति इत संज्ञा कार्यं। किमस्ति? इदमस्ति इत संज्ञा कार्यं चितः अंत उदात्तो भवति इति अंतोदात्तत्वं यथा स्यात्। अर्थात् यदि चकारस्य इत संज्ञा क्रियते तर्हि चितः इति सूत्रेण अत्र केशचणः केशचुञ्चुः इति यः चणप्रत्ययान्तः चञ्चुक् प्रत्ययान्तः शब्दः सः अंतोदात्तः स्यात् इति अत्र वर्तते स्वरूपम्। फलतः अत्र चित् कार्यस्य चितः इति सूत्रेण अंतोदात्त विधान रूपस्य सत्वात् अत्र तु इति संज्ञा भवितुमर्हति एव। तस्य विषये समाधानं करणीयम्। भाष्यकारः चिन्तयति अत्र चुञ्चुक् चणप् इति उभौ अपि प्रत्ययौ पितौ अपि वर्तेते। चुञ्चुक् चणप् अनुदात्तौ सुप्पितौ इति सूत्रेण तत्र ये पित् प्रत्ययाः ये च सुप्रत्ययाः ते अनुदात्ताः भवन्ति। तर्हि यदा चुञ्चुक् प्रत्ययान्तः चणप् प्रत्ययान्तः अन्तोदात्तः भवति तर्हि तत्र पित् करणम् अनर्थकं स्यात्। पित् करणस्य किमपि प्रयोजनं न भवितुमर्हति। पित् करणम् इदानीं किमर्थं स्यात्? यतोहि पित्करणमपि तत्र वर्तते स्वरार्थमेव। अत्र चकारस्य संज्ञायां जातायां चित् स्वरः स्यात्, तर्हि पित् स्वरस्य स्वरूपं कथं सिद्ध्यति? अत्र उच्यते पित्करणं किमर्थम् इति चेत् पर्यायार्थम्। पित्करणं किमर्थम् इति चेत् पर्यायार्थम् एतस्य पर्यायार्थं स्यात्। किं तात्पर्यम् एतस्य? अर्थात् चित् अपि वर्तते पित् अपि वर्तते। उभयोः स्वरयोः युगपथ समवधानं भवितुमर्हति इति कृत्वा शास्त्रवैयर्थ्यक्रिया अत्र पर्यायता स्यात्। एकदा तत्र चिता इति सूत्रेण तोदात्तः स्यात्, एकदा तत्र अत्र पित्वात् अन्तोदा तत्र अन्तः तत्र चुञ्चुक् शब्दः चुणुप् इति शब्दः प्रत्ययः अत्र अनुदात्तः स्यात्। फलतः अत्र एवं करणीयं भवति। एतस्य समाधानं भाष्यकारः वदति एवं तर्हि यकारादि चुञ्चुक् चणपौ
अत्र चुंचुप प्रत्यय चणक प्रत्यय उभौ अपि प्रत्ययौ यकारादौ करणीयम्। अत्र य चुंचुप य चणक एवं रूपेण तेषां स्वरूपं तयोः स्वरूपं स्यात्। किन्तु अत्रापि तथैव प्रश्नः, किं यकारः न श्रूयते? अत्र यकारस्य श्रवणं न भवति। उच्यते लुप्त निर्दिष्टो यकारः। अत्रापि यकारः लुप्त निर्दिष्टः, अर्थात यस्मिन् समये विधानं भवति चुंचुक प्रत्ययस्य चण प्रत्ययस्य तस्मिन् समये सः यकारः दृश्यते, किन्तु सूत्र स्वरूप विषये तस्य श्रवणं नास्ति इत्यर्थः। पूर्वं निर्दिष्टः अत्र लुप्त निर्दिष्टः इत्यस्य किं तात्पर्यं? लुप्त निर्दिष्टः पूर्वं निर्दिष्टः पश्चात् लुप्तः। अत्र पूर्वं निर्दिष्टः पश्चात् लुप्तः इति पूर्व निर्दिष्टः। अत्र समासः राजन्तादिषु परम इति सूत्रेण अत्र समास विषयाणि चिंता भवति। अत्रैव लिखितम् अत्र कैयटेन राजन्तादेः आकृतिगणत्वात् भाष्यकार वचनात् वा पूर्वकालस्य परनिपातः, पूर्वकालस्य परनिपातः अथवा लुप्तोयम प्रतिज्ञातो लुप्त निर्दिष्टः, लुप्तोयम इति प्रतिज्ञातः इति लुप्त निर्दिष्टः एवं रूपेणापि तथा विधानं कर्तुं शक्यते। अर्थात अत्र मध्यम पदलोपी समासः भवति इति तत्र चिन्त्यते। फलतः अत्र कश्चन दोषः नास्ति। भवतु नाम अत्र दोषः, अन्यत्र तत्र दोषः भवतु। कुत्र दोषः? इर उपसंख्यानम्, यत्र इर इति संज्ञकं भवति, इर इति उपसंख्यानं करणीयम्। यथा रुधिर आवरणे इति धातुः अरुधत् अरौसीत्, अत्र इर इत्यस्य इति संज्ञा वर्तते। इरितो वा इति सूत्र नहीं, तत्र इर इत्यस्य इति संज्ञा भवति। तत्र अरुधत् अरौसीत् इत्यत्र दोषः स्यात्। कः दोषः स्यात्? कश्च विचारः अत्र उच्यते। इर उपसंख्यानम् इत्यस्मिन् विषये इरितो वा इत्यत्र इर इति समुदायानुकरणम् इर इति यस्य सोयम् इर्थ इति समुदायस्य च अध्यलात्मकत्वात् अप्राप्ता इति संज्ञा उपसंख्यायते। अर्थात एतस्यापि संज्ञा करणीया। समुदायस्यैव इति संज्ञा संबंधे अवयवाः पारतन्त्रात् इति संज्ञा न लभन्ते। समुदायस्यैव इति संज्ञा संबंधे चेत् समुदायस्य इति संज्ञा क्रियते, अर्थात इत्यापि संज्ञा क्रियते, रो इत्यस्यापि संज्ञा पृथक् पृथक् क्रियते चेत् तन्न कर्तुं शक्यते। समुदायस्य एव इति संज्ञा संबंधे अवयवाः पारतन्त्र्यात्, अवयवाः तत्र परतन्त्राः भवन्ति इति कृत्वा समुदाय घटकत्वात् अतः इति संज्ञा न स्यात् इति तत्र प्रश्नः। अतः इर इत्यस्य अर्थात् इर इत्यस्य इति संज्ञा वक्तव्या इति तात्पर्यम्। अत्र इदित्वाभावात् यदा तत्र इरि इत्यस्य इति संज्ञा क्रियते तर्हि इदित् इत्येन नुमागमोऽपि न भवितुमर्हति। अन्यथा ईकारस्य इति संज्ञा क्रियते, रकारस्य संज्ञा क्रियते, तदा इदित्वस्य सत्त्वात् इतो नुम् धातु इति नुम् ग्रहणम् अत्र भवितुमर्हति। अतएव उच्यते न लभन्ते इति इत्यत्वाभावात् नुमभावः न नयो सति स्वरितेत् इत्यात्मनेपदं न प्राप्नोति। अतः स्वरितेत् इत्यनेन इति आत्मनेपदं न प्राप्नोति। तदा उच्यते नैष दोषः स्वरितत्व प्रतिज्ञान सामर्थ्यात् अवयवगतं स्वरितत्वं समुदाये आरोपयिष्यते। अवयवगतं तत्र स्वरितत्वस्य समुदाय आरोपात् तथा भवितुमर्हति इति अत्र विचारः। तात्पर्यमेवमेव यत् अत्र इर्लोपस्य उपसंख्यानं करणीयम्, अन्यथा तत्र इदिति नो नुम् धातु इत्यस्य प्राप्तिः स्यात्। यदा इरिति समुदायस्य लोपः क्रियते तदा न कश्चन दोषः। अत्र उच्यते इरिति समुदायस्य स्यात् तर्हि अत्र रुधिर आवरणे अत्र उभयपदीयं धातु
तत्र स्वरितेद् वर्तते तर्हि स्वरितत्वं कथं स्यात्? तो स्वरितेत्वं विधानाय उच्यते स्वरितत्व प्रतिज्ञान सामर्थ्यात् अवयवगतं स्वरितत्वं समुदाय आरोपिष्यते। अवयवगतं यत् स्वरितत्वम् अर्थात् इकार तत्र इकारः स्वरितः तत्र वर्तते तस्य तद्गतं यत् स्वरितत्वं तत् समुदाये रुद्ध इत्यत्र आरोप्य सः धातुः उभयपदी भवति तात्पर्येण तत्सिद्ध्यते। अत्रोच्यते अवयवग्रहणात् सिद्धम् अर्थात इर् इत्यस्य इत संज्ञा विधानाय किमपि नूतनं वाक्यं नोपदेष्टव्यम्। कथं तत्र कार्यं स्यात्? अवयवग्रहणात् सिद्धम् अवयवशः लोप विधानं स्यात्। कथं लोप विधानं स्यात्? रेफस्य अत्र हलन्त्यम् इति भविष्यति इकारस्य उद्देश्य नासिक इति। अत्र इर् इति अनुबन्धः तत्र रेफस्य हलन्त्यम् इति सूत्रेण लोपः स्यात्। इकारस्य च अनुनासिकत्वात् नासिक इति सूत्रेण लोपः स्यात्। फलतः इर् इति समुदायस्य एवं अवयवशः लोपे कृते सति तत्र न कश्चन दोषः इति अत्र समाधानं विहितं भाष्यकारेण। किन्तु अत्रापि कश्चन दोषः आपतति। अवयवग्रहणात् इति चेत् इदिद्विधि प्रसंगः अर्थात यदा अवयवशः लोपः क्रियते तर्हि अयं धातुः इदित् भवति। एतत्वात् अत्र इतो नुम् धातुः इति नुम् स्यात्। अवयवग्रहणात् चेत् इदिद्विधिरपि प्राप्नोति भेत्ता छेत्ता इतो नुम् धातुः इति नुम् प्राप्नोति। विधिर्विधारणे छिदिर्द्वैधीकरणे अत्रापि इर् इति वर्तते। इत्यस्यापि लोपः संज्ञा र इत्यस्यापि संज्ञा अनयोः तस्य लोपः इत्यनेन लोपः। तर्हि भिदापि धातुः इदित् भवति छिददापि इदित् भवति। तर्हि अत्र इतो नुम् धातुः नुम् स्यात् अनर्थकरूपसिद्धिः स्यात्। कथं तत्र वारणं भवितुमर्हति? एतस्य विषये उच्यते यदि पुनः अयम् इदित् विधिः कुम्भिधान्य न्यायेन विज्ञायते। कुम्भिधान्य न्यायः कः वर्तते? तद् यथा कुम्भिधान्यः श्रोत्रियः इत्युच्यते। पूर्व समये एवं भूताः तपस्विनः ब्राह्मणाः आसन्। ये संग्रह विषये तेषु चिन्तनं नासीत्। घट परिमितं यदा अन्नं तस्य गृहे भवति तदैव ते आत्मानं धन्यं ते मन्यन्ते स्म। अधिकं यद् अन्नं भवति तस्य ते दानं कुर्वन्ति स्म। संग्रह विषये तेषां चिन्ता नासीत्। अधुना यथा तत्र परिमितं वर्षपर्यन्तस्य कृते अन्नस्य यत् संग्रहः क्रियते सर्वैः अपि तथा दृश्यते। तत्रापि तत्र ब्राह्मणभिन्नाः तत्र श्रोत्रियब्राह्मणभिन्नाः जनाः एतत् कुर्वन्ति स्म। श्रोत्रियाः अतीव त्यागशीलाः ते घट परिमितमेव अन्नं संग्रहं कुर्वन्ति स्म। तस्मात् अधिकम् अन्नं ते न स्वीकुर्वन्ति स्म। एषः विषये एव एतत् चिन्तनं वर्तते। कुम्भिधान्यः श्रोत्रियः इत्युच्यते। यस्य कुम्भ्यामेव धान्यं स कुम्भिधान्यः एव कारात्र वदति। कुम्भी भिन्ने पात्रे तत्र अन्नं नासीत्। यत्र यस्य कुम्भ्यामेव धान्यम् अत्र कुम्भी इति वर्तते। अर्थात् ह्रस्वः घटः कुम्भी। तत्र यः घटः तत्र दीर्घः भवति कुम्भः तस्य ग्रहणमत्र न क्रियते। कुम्भी इत्यत्र यत्र शेटकद्वयपर्यन्तं वा अधिकतया यत्र जलादिकम् आयाति तत् कुम्भी इति भवति। यत्र तु अधिकमपि आयाति एवं भूतं यत् स्वरूपं तस्य स्यात्। यत्र खारीपर्यन्तं
तत्र तु तस्य न ग्रहणं कर्तव्यम्। अत्रैव कुम्भी शब्द अत्र कथितः वर्तते। कुम्भ्यामेव धान्यं यस्य कुम्भीधान्यं यस् पुनः कुम्भ्यां चान्यत्र च धान्यं नासौ कुम्भीधान्यम्। अतएव अत्रापि यत्र केवलम् इकारस्यैव इतसंज्ञा तस्यैव ग्रहणं, यत्र च इकारस्य रेफस्य अन्यस्य वा इतसंज्ञा वर्तते तस्य ग्रहणं न भवति। हेतोनुं धातोः इत्यनेन यत्र इकारस्यैव इतसंज्ञा, यथा कुम्भ्यामेव धान्यं स कुम्भीधान्यं, तदैव यत्र इकारस्यैव इतसंज्ञा स इदित्। यदा टुनदि समृद्धौ, अत्र नदी इत्यत्र केवलम् इकारस्यैव इतसंज्ञा वर्तते। अत्र तु इर इत्यस्य संज्ञा, इकारस्यापि संज्ञा रेफस्यापि संज्ञा वर्तते कृत्वा एतस्य ग्रहणं तत्र इदित् इत्यनेन न भवितुमर्हति। फलदत्र न कश्चन दोषः इति समाधानमत्र दत्तम्। एतस्मिन् विषये वदति यत् नायम् इदिद्विधिः कुम्भीधान्यन्यायेन शक्यः विज्ञातम् इह हि दोषः स्यात् टुनदि समृद्धौ। अत्रापि दोषः स्यात्, अत्र टु इत्यस्यापि संज्ञा भवति, तर्हि अत्रापि दोषः भवितुमर्हति। फलतः एतत् समाधानम् उचितं नास्ति। अग्रेपि तत्र भूयान् विचारः वर्तते। तस्मिन् विषये श्वः वयं तत्र चिन्तास्मः। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।